శ్రీ దుర్గా అధ్యాయం మూడవాధ్యాయం చరిత్ర సేనాధిపతులతో పాటుగా మహిషాసుని వధించుత ఉద్మరుణమా శిరోమాలి రక్త పయోధరాన్ విద్యా భీతి వరం हस्ताब्जै दधतीम् त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् देवीम् बद्धहिमांशु रत्नमुकुटां वन्देरविन्दस्थिताम् ॐषिरुवाच निहन्यमानन्तत्सैन्यमवलोक्यमहासुरः सेनानीचिक्षुरः कोपाध्ययो योद्धुमथाम्बिकां स देवीं शरवर्षे समरे सुरः यथा मेरुगिरे शृङ्गन्तो यवर्षे तो यदः तस्य चित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् चैव वाजिनाम् चिच्छेद च धनुःसध्योद्वजञ्चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्चिन्न धन्वा विरतो हताश्वो हत सारथिः अभ्यधावतता देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्ण मूर्धनि नाजघान सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राहशूलं सकोपादरुणलोचनः चिक्षे तस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरा दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिहताम् भूमौ पातयामास निष्प्रभाम् भग्नाम् शक्तिम् निपतितान् दृष्ट्वा क्रोधसमन्वितः चिक्षेपचामरशूलम् बाणैस्तदपि ततः सिंहसमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिण युध्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिण करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामासचोद्धतं वाष्कलम्भिन्दिपालेन बाणैस्ताम्रन्तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहन् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासि नाकायात् पातयामासवै शिरः दुर्धरन् दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं सङ्ख्यीयमाणे तु स्वसैन्ये महिषासुरः

कांश्चित्तुण्डप्रहारेण कुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चित् अपरान्नादेन ना भ्रमणेन च निश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपञ्चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः शृङ्गाभ्यां पर्वतानुच्चां चिक्षेप चननादच वेगभ्रमणभिक्षुण्णामही तस्य व्यशीर्यत प्लावयामास सर्वतः धृतशृङ्गविभिन्नाश्च खण्डं खण्डुर्गनाः यु श्वासा निलास्ता इति क्रोधसमात्मातमापतन्तम् महासुरं दृष्ट्वा सा चण्डिका कोपम् तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य तत्याजमाहिशं रूपं सोपि बद्धो महामृधे तत भवत्सद्यो भवत् सद्यो यावतस् यावत्तस्यांबिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहन्तञ्च कर्ष जगर्ज कर्ष तस्तु करं देवी खड्गेन निरकृन्त ततो महासुरो भूयो माहिशं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचना न नर्दचासुरत्सोऽपि विषाणाभ्यां चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितां स्थेन चूर्णयन्ती शरोत्करैः उवाच देव्युवाच गर्जगर्जक्षणं मूढमधु मया त्वयि हतेऽत्रैव गर्जिष्यन्त्या सुदेवताः ऋषिर्वाचा एवमुक्त्वा समुत्पत्य सारूढातम् पादेनाक्रम्य कण्ठे च शूले तत सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्त्वानि पातितः ततो हाहाकृतं सर्वं दैत्यसैन्यम् न नाशतत् प्रहर्षं च परम् जग्मुस्सला देवता सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननुतुश्चाप्स्तरो ॐ जय जय श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये महिषासुरमोक्षो नाम तृतीयः